ॐ श्रीकृष्णपरमात्मने नमः अथ दशमोऽध्यायः विभूतियोगः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुस्सुरगणाः प्रभवं न मघर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशघा यो मामजमनादिं च वेत्ति लोकमहेश्वरम् सर्व पापै प्रमुच्यते बुद्धिर्ज्ञानमसंमोहग क्षमासत्यं दमशमगा सुखं दुःखं भवो भावो भयञ्चा भयमेवजा अहिंसा समता तुष्टिः तवोदार्यस्य सूर्य भवन्ति भावा भूतानां महर्षयः पूर्वे, चत्वारो मनवस्तथा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतधा सोविकम्पेन योगेन युज्यते नात्र संशयगा अघं सर्वस्य प्रभवो सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताघ मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं ष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि तं येन माम् उपयान्ति ते तेषामेवानुकम्पार्थम् अगमज्ञानजन्तमघा नाशयाम् परम धाम अलितम परमम भवान पुरुषम शाश्वतम दिव्यम आदि देवमजं विभुं आघुस्वामृषय सर्वे देवर्षिर्नारदस्तथा असितो देव व्यासघ स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशवा न हि ते भगवन्व्यक्तिं विदुर्देवानदानवा स्वयमेवात्मनात्मानम् भूतभावनभूतेश देवदेवजगत्पते वक्तुमर्घस्य शेषेण दिव्यात्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठसि कथं विद्यामघं योगिन् त्वां सदा परिचिन्तयन् चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयग प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अगमात्मा गुडाकेश सर्वूताशयस्थित अघिश्च मध्यम चूता विष्णुः आदिनाघम विष्णु ज्योतिषाम्रविदुमचिमुता नक्षत्राण शशी वासवधा इन्द्रियाणां मनश्चास्मि भूतानामीश्वर रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामघं पुरोधसां च मुख्यं मां विद्धि पार्थबृहस्पतिं सेनानीनामघं स्कन्दग सरसामस्मि सागरः महर्षीणां भृगुरघं गिरामस्मेकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः उच्छैः श्रवसमश्वानां विद्धिमाममृतोद्धवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामघं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पग सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानाम् वरुणो यादशामघम् पितॄणा पर्यमा चास्मि यमः संयमतामघं प्रह्लादश्चास्मि दैत्यानां मृगाणां वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामशस्त्रभृतामघम् झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाघमर्जुन अध्यात्मविद्याविद्यानां वादप्रबतामघम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयो का धाता विश्वतो विश्व मृत्यु मृत्युसागम उद्भव भविष्यता कीर्तिश्रीर्वाच्य नारीण स्मृतिर्मधाधुतिमा बृहस्त सां गायत्री छंदमग मासानां मार्गशीर्षोघं ऋतूनां कुसुमाकर द्यूतं छलयतामस्मि नामघं जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामघम् पाण्डवानां धनञ्जयः मुनीनामप्यघं व्यासः कवीनामुशना कविः दण्डोदमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुख्यानां ज्ञानं ज्ञानवतामघं यच्चापि सर्वभूतानाम् ीजं तदहमर्जुना न तदस्ति विना यत्स्यात् मया भूतं च राचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तपा विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमे भवा तत्तदेवावगच्छ त्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विश्वागमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम शमोऽध्यायघ हरिः ॐ तत्सत् श्रीकृष्णार्पणमस्तु